अथ देव्याः कवचम् ॐ अस्य कवचस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः चामुण्डादेवता अङ्गन्या सुप्तमातरो बीजम् दिग्बन्ददेवतास्तत्त्वम् सप्तशती पाठाङ्गत्वेन जपे विनयोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुह्यं परमं लोके सर्वक्षाकरन्नृणान् यन्यकस्यचिदाख्यातन् तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकम् देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्री च द्वितीयम् ब्रह्मचारिणी तृतीयञ्चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमौ स्कन्दमातेति कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमम् नमो सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमेश्चैव भयाताः शरणं गताः न तेषाञ्जायते किञ्चि दशभौरणसङ्कटे नापदन्तस्य पश्यामि शोकदुःखभयन्न हि यैस्तु भक्त्या स्मृता नूनन् तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसेत्तान्न संशयः प्रेतसंस्थातु चामुण्डा वाराही महिषासना स्मारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा शिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरित्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मीहंसमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खञ्चक्रदां शक्त्यु शक्तिं च मुसलायुधम् खेटकन्तोमरम् चैव परशुम् पाशमेव च कुन्तायुधं त्रिशूलञ्च दैत्यानां देहनाशाय भक्तानामभयाय च धारयित्यायुधानीत्थन् देवानां च हिताय वयी नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहिमान्देविदुष्प्रेक्ष्ये शत्रूणां भयवरदिनी प्राच्यां रक्षतु मामैन्द्रि आग्नेयामग्निदेवता दक्षिणेव तु वाराहि नैऋत्यां खड्गधारिणी प्रतीचां वारुणी रक्षेत् वायव्या मृगवाहिनी उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा शववाहना जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनीक्ष्ये दुमामूर्ध्नि व्यवस्थिता मालाधरिल्लाटे च भ्रुवो रक्ष्ये यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनि चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलोकालिका रक्ष्येत् कर्णमूले तुशाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला च सरस्वती दन्तान् द्रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकाञ्चित्रघण्टा च महामाया च तालुके कामाक्षी चिबकं रक्षे वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकान्नलकूबरी स्कन्दयोः खड्गिनी रक्षेत् बाहूमे वज्रधारिणि हस्तयोर्दण्डिनि रक्षेत् दम्बिकाचाङ्गुलीषु च नखाच्छूलेश्वरी रक्षेत् कुक्षो रक्षे कुलेश्वरी स्तनौ रक्षेन्महादेवी मनःशोकविनाशिनि अर्धैर्ललितादेवी उदरे शूलधारिणि नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतनाकामिकामेढ्रं गुदे महिषवाहिनी कट्यां भगवती रक्षेत् जानुनि विंध्यवासिनी जङ्गे महाबला रक्षेत् सर्वकामप्रदायिनि गुल्फयोर्नारसिंही च तु तैजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी नखान्दंष्ट्राकराली च केषांश्चैह्वोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसां मांसा न्यस्तिमेधांसिपार्वती अन्त्राणि कालरात्रिश्च पित्तञ्चमकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा नखज्वाला मवेद्या सर्वसन्दिषु शुक्रं ब्रह्माणि मे रक्षेत् छत्रेश्वरी तथा अहङ्कारमनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापान तथा व्यान मुदानञ्च समानकं वज्रहस्ताच मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयुरक्षतु वाराही धर्मौ रक्षतु वैष्णवी यशक्कीर्तिं च लक्ष्मीं च धनविद्याञ्च चक्रिणि गोत्रमिन्द्राणि मे रक्षेत् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपता रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यः स्थानं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी पदमेकन्न गच्छेत्तु यदिच्छैच्छुभमात्मनः कवचेनावृतो नित्यै यत्र यत्रैव यत्र गच्छति तत्र विजयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वयमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः त्रैलोकेतु त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचन् देवानामपि दुर्लभम् यः पठे प्रयतो नित्यं त्रिश त्रिसन्ध्यं श्रद्धयान्वितः कला भवेत्तस्य त्रैलोक्येष्व पराजितः जीवेत् वर्षशतं साग्रमपमृत्युविवर्जितः नश्यन् दिव्याधयः सर्वे लूताविस्फोटकादयः स्थावरञ्जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कूष्माण्डाभैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजोवृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीञ्चडीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननं तावत् मेदिन्या सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानैः यत्स्रुैरपि रपिदुर्लभं प्राप्नोति पुरुषो नित्यम् महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते दि कवचं सम्पूज्य